संस्थाप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कुतश्च नेति एतगुं हवावनतपति किमहगुं साधुना करवं किमहं पापमकरवमिति स एवं विद्वानेते आत्मानग्स्पृणुते उभेहे वैषयेते आत्मानग्स्पृणुते य एवं वेद इत्युपनिषत्। ॐ शान्ति शान्ति शान्तिः। वरुणं पितरं वससार भगवो ब्रह्मेति तस्मादेतत्प्रोवाच अन्नं प्राणं चक्षुः मनो वाचमिति तद्ब्रह्मोवाच वेदो आदिमानि जायन्ते येन दातानि जीवन्ते यत् प्रयत्यपि संस्पृशन्ति तद्विजिज्ञासस्व तद्ब्रह्मेति स तपोतप्यत। तपस्तप्त्वा अन्नं ब्रह्मेति व्यजानात् अन्नाद्येव खल्विवानि भूतानि जायन्ते अन्नेन जातानि जीवन्ति अन्नं प्रयं यदि संविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार आदि भगवो ब्रह्मेति तगुं होवाच तपसा ब्रह्मविजिज्ञासस्व तपो ब्रह्मेति तपोतप्यत स तपस्तप्त्वा प्राणो ब्रह्मेति व्यानात् प्राणाद्येव कल्विमानि भूतानि जायन्ते प्राणेन जातानि जीवन्ति प्राणं प्रयन्त्यपि सहस्रपात् प्रभोमिं विश्वतो कृत्वा अद्यनिष्ठद्वशाङ्गुलं पुरुषैवेदं सर्वं तत्त्वस्येषा नो यदन्नेनातिरोहाति एतावानस्य महिमातोज्जायांश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वौ दैत्पुरुषः पादोऽस्येह भवः पुनः ततो विश्वं व्यक्रामत्साशनानशने अभि तस्माद्विराळा जायत विराजो अधिपुरुषः स जातोऽप्यारिच्यत पश्चाद्भूमिमथो पुरः पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीधाज्यं ग्रीष्म इत्मः शरद्धविः तैयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमक्रतः तेना देवा आयजन्त साध्या ऋषायश्च तस्माद्यज्ञात् सर्वहतः सम्भूतं पृषदाज्यम् पशूंस्तांश्चक्रे वायव्यानारण्यान् ग्राम्याश्च तस्माद्यज्ञात् सर्वहतः ऋचः सामानि जग्निरे छन्दांसि जग्निरे तस्मादजायत तस्मादश्वा जायन्त ये केचोभयदातः गावो हजग्निरे तस्माज्जाता जावयः यत्पुरुषं व्यदाधुः कतिधा व्याकल्पयन् मुखं किमस्य कौ बाहू काहूरुः पादावुच्येते ब्राह्मणोऽस्य
तस्य मुखामासेत बाहोराजन्यः कृतः ऊरो तदस्य यद्वैश्यः पद्भ्या शूद्रो आजायत चन्द्रमा मनासो जातश्चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणा वायुराजायत नाभ्यासेदन्तरिक्षं शीर्ष्ण्यो यौ समावर्तत पद्भ्यां भूमिर्दिशश्रोत्रा तथा लोका आकल्पयन् सप्तास्यासन् परिधयस्त्रिः सप्त समिधः कृताः देवा यद्यज्ञं तन्वाना अभग्नन् पुरुषं पशुम् यज्ञेन यज्ञमायजन्त देवा तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः हरिः ॐ अतो देवा आवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामाभिः इदं विष्णुर्विचक्रमे त्रेधा निदाधे पदम् समूढमस्य पांसुरे त्रीणि पदा विचक्रमे विष्णुर्गोप अदाभ्यः अतो धर्माणि धारयन् विष्णो कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य वृज्यः सखा तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयाः दिवेव चक्षुरातातं तद्विप्रासो विपन्यवो जागृवां सस्समिन्धते विष्णोर्यत्पारमं पदम् ॐ स्वाधिष्ठयामधिष्ठया पवस्वसो मधाराय इन्द्राय पातावे सुतः रक्षोः विश्वचर्षनिरभियो निमयो हतम् द्रुणासदस्तमासाधत वरिवो धातामो भवमम्हिष्ठो वृत्रहन्तामः परशिराधो मघोनाम् अभ्यश्च महानां देवानां वीक्तिमन्धासा अभिवाजामुतश्रवाः तदिदर्थं दिवे दिवे इन्दोत्वेन आशसाः वारेण शश्वातातना तमे मन्वे समर्य आगृह्णन्ति योषाणो दशा स्वसारः पार्ये दिवे तमे मिन्वन्ति ग्रुवोदमन्ति बाकुरुं धृतिं त्रिधातो वारणं मधो अभीममग्न्या उत श्रीणन्ति धेनवः शिशुम् सोममिन्द्राय पातावे अस्येदिन्द्रो मदेश्वा विश्वा उत्तराणे जिघ्नते शूरो मगाचामं हते ॐ संस्पृष्टं धनामुभयं समाकृतमस्मभ्यं दत्तां वरोणश्च मन्युः भियं ददानारुदा एषु शत्रावः पराजितासो अपरिलायं ताम् ॐ भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थानोद्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरेश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः
अप्रमेयो ऋषिकेश पद्मनाभो मलप्रभुः विश्वकर्मा मनुस्त्वष्टास्तविष्टस्तविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रदर्तनः प्रभूतस्त्रिकुब्धाम पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजाभवः अहः संवत्सरो व्याल प्रत्यय सर्वदर्शनः अजः सर्वेश्वर सिद्ध सिद्धि सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोग विनिश्रुतः वसुर्वसुमनः सत्यः समात्मा संवितः समः तत्पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनि शुचिश्रवाः अमृतः शाश्वतस्तानुर्वरारोहो महातपाः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजः प्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाजितः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनप्रांशुरमोघः शुचिरूर्जितः अतीन्द्रसङ्ग्रहः सर्गो धृतात्मा नियमो यमः स्वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमान् मे आत्मा महादृदृक् महेश्वासो महीभक्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिद्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभस्तुतपा पद्मनाभ प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्दाता सन्धिमान् स्थिरः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्भिः वाचस्पतिरुदारधीः अग्रणीर्ग्रामणीर्श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संकृतः संप्रमर्दनः अहः संवर्तको वह्निररिणोदरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्छुचिः सिद्धार्थ सिद्ध संकल्पः सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरोगो बृहद्रूपः शिपिविष्टप्रकाशनः ओजस्तेजोद्युतिधरप्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो शक्तिरूपश्च सहस्रजितनन्तजित् इष्टो विशिष्ट शिष्टेष्ट शिखण्डीनहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः प्राणधो वासवानुजः अपां निधननिष्ठानमप्रमर्तप्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभो रवीन्द्राक्ष पद्मगर्भः शरीरभृत् महर्दुर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः भिक्षरो रोहितो मार्गो हेतुर्दामोदरः कारणं कर्ता विकर्ता
व्यवसायो व्यवस्थानस्संस्थानस्तानदो ध्रुवः परर्दिर्परमस्पष्टस्तुष्टपुष्टशुभेक्षणः रामो विरजो मार्गो नेयो नयोनयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्रणवपृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावनस्तानुप्रमाणं बीजमव्ययम् अर्थो नर्थो महादोषो महाभोगो महाधनः अनिर्विण्णस्तमिष्टो भूर्धर्मयूपो महामकः नक्षत्रिणीर्नक्षत्री क्षमक्षामः समीहनः यज्ञेज्यो महेशेन्द्रकतृसत्तं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नादयेव च आत्मयोनि स्वयं जातो वैकानः सामगायनः कीनन्दनस्रष्टा पापनाशनः शङ्खबृन्नन्दकी चक्री चाङ्गदन्वागदाधरः रताङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इति मनमाली गदीशाङ्गी शङ्की चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु नारायणो विष्णुर्वासुदेवोऽभिरक्षतु माली गदीशाङ्गी शङ्की चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने वंदे कर्म हरिदेव परो हरिदेव गुरु हरिदेव जगत् पितृमातृगतिः न ततोऽस्य परं जगदीड्यतमं परमत्परतः पुरुषोत्तमतः सदलं बहुलोकविचिन्तनया भ्रमणं कुरु मानसमीशपदे यततोऽपि हरे मदसंस्मरणे सकलं हृदयं भजति तदस्तु विमुक्तिपदं पदम् पुटिमेषति तत् मृदामलसत्यवचं परमं शपथेरितमोच्चितबाहुयुगम् न हरे परमो न हरे सदृश परमः सदु सर्वचिदात्मगणात् यदि नाम परो न भवेत् स हरिः कथमस्य वशे जगदेदबभो यदि नाम न तस्य वशे सकलं कथमेव तु नित्यसुनर्भवेत् न च कर्म विमालमलाकलगुणा प्रवक्षमचित्तनुतिद्यतः चिदचित्तनु सर्वमसौ तु हरिर्यमदेयति वैदिकमस्ति वचः व्यवहारविदाति गुरोर्जगतां न तु चित्तगता स हि चोद्यपरम् बहवः पुरुषः प्रवरो हरिरेत्यवदत्वयमेव हरिः चतुरानन पूर्वविमुक्तगणा हरिमेत्य तु पूर्वस्यैव सदा नियतो च विनीचतयैव निजां स्थितिमापुरति स्वपरं वचनम् आनन्दतीर्थसन्नाम्ना पूर्णप्रज्ञाविदायिता वासुदेव परिमेय सुदामन् शुद्ध सदोत्थित सुंदरीकांता धराधर धारण वेदुरधर्ता
सौधृति दीदिति वेदृविदाता अधिकबन्धं रन्दय बोधा चिन्दिपिदानं बन्धुरमद्दा केशव केशव शासक वन्दे पाशधरार्चित शूरवरेशा नारायणामलकारण वन्दे कारण कारण पूर्णवरेण्या माधव माधव साधक वन्दे बाधक बोधक शुद्ध समाधे गोविंद गोविंद पुरंदर वन्दे स्कंद सुनंदन वंदित पादा विष्णु सृजिष्णु ग्रसिष्णु विवन्दे कृष्ण सदुष्ण वदिष्णु सुदृष्णु मधुसूदन दानव साधन वन्दे दैवतमोदित वेदित पादा त्रिविक्रम निष्क्रम विक्रम वन्दे सुक्रम संक्रम हुंकृत वक्त्रा वामन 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 वन्दे सामन सीमन शामन सानो श्रीधर श्रीधर शंदर वन्दे भूधर वार्धर कंदर दारिन् ऋषिकेश सुकेश परेश विवन्दे शरणेश कलेश बलेश सुकेश पद्मनाभ शुभोद्भव वन्दे संभृत लोक बराबर भूरे दामोदर दूर तरांतर वन्दे दारित पारग पार परस्मात् आनंद तीर्थ मुनीन्द्र कृता हरिगीतिरियं परमादरतः परलोक विलोकन सूर्य निभा हरिभक्ति विवर्धन शौण्ड्यतमा इंदिरा चंचला कांगनीराधितं वन्दरोद्धरिरुत्योद्भुजा भोगिनं प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डनं प्रीणयामो वासुदेवं सृष्टिसंहारलीलाविलासाददं पुष्टषाड्गुण्यसद्विग्रहोल्लासिनं दुष्टनिःशेषसंहारकर्मोद्यतं हृष्टपोष्टानुशिष्टप्रजासंश्रयं प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डनं प्रीणयामो वासुदेवम् उन्नत प्रार्थिता शेष संसाधकं सन्नतालौकिकानन्दद श्रीपदं भिन्न कर्माश्रय प्राणि संप्रेरकं सन्न किं नेति वेद्वत्सु मीमांसितं प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डलं प्रीणयामो वासुदेवं विप्रमुखैः सदा वेदवादोन्मुखैः सुप्रतापैः क्षितिजेश्वरैः चार्चितम् अप्रसत्योरुसं विगुणं निर्मलं सप्रकाशादरानन्दरूपं परं प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डनं प्रीणयामो वासुदेवम् अत्ययो यस्य केनापि न क्वापि प्रत्ययो सत्यसङ्कल्पये ओ हरेण्यो वशि मध्यनूमे सदा वेदवारोदितं प्रीणयामो वासुदेवं
नश्यतां दूरगं सर्वदाप्यात्मगं वश्यतां स्वेच्छया सज्जने स्वागतं प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डलं प्रीणयामो वासुदेवम् अग्रजं यस्य सज्जामगत्याकृतिं विग्रहो यस्य सर्वे गुणा एव हि उग्रः ज्योतियस्यात्मजात्यात्मजा चक्रुधि तत्सदा यः परं दैवतं प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डलम् अच्युतो यो गुणैर्नित्यमेवाखिलैः प्रच्युतो शेषदोषैः सदा पूर्तिता उच्यते सर्ववेदोरुवादैरजा स्वर्चितो ब्रह्मरुद्रेन्द्रपूर्वैः सदा प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डलम् धार्यते येन विश्वं सदा जादिकं वार्यते शेषदोषं निजाध्यायिनं पार्यते सर्वमन्मयत् पार्यते पार्यते चाकिलं सर्वभूतैः सदा प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डलम् प्रीणयामो वासुदेवं सर्वपापानि यत् संस्कृते संक्षयं सर्वदा यान्ति भक्त्या विशुद्धात्मनं सर्वगौर्वादिकीर्वाणसंस्थानदा कुर्वते कर्म यत् प्रीयते सज्जन प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डलं प्रीणयामो वासुदेवम् अक्षयं कर्म यस्मिन् परे स्वर्पितं प्रक्षयं यान्ति दुःखानि नामकः अक्षरो योजनः सर्वदैवामृता कुक्षिगं यस्य विश्वं सदा जादिकम् प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डलं प्रीणयामो वासुदेवं नन्दितीर्थोरुसन्नामिनो नन्दिन सन्ददाना सदानन्ददेवे मतिं मन्दः सारुणा पाङ्गदत्तोन्नतिं वन्दिता शेषदेवादिवृन्दं सदा प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डलं प्रीणयामो वासुदेवं प्रीणयामो वासुदेवं प्रीणयामो वासुदेवम् देवस्य भद्रस्सः सोयतो
ಅವನು ಬರೋದು ಬಟ್ ನೀವು ಬರೋದಕ್ಕೆ ಸೋಷಿಯಲ್ ಪರ್ಸನ್ ಅವನಿಗೆ ಅಲ್ಲಿ ಗೊತ್ತಾಗಲ್ಲ ನೆಕ್ಸ್ಟ್ ಇಯರ್ प्रोष्ठीश विग्रह सुनिष्ठेवनोद्धत विशिष्टाम्बुचारि चलते कोष्ठान्तरायित विचेष्टागमोघ परमेशीडि तत्त्वमवमाम् प्रेष्ठार्कसूनुमनुचेष्टार्थमात्मविरतीष्टो युगान्तसमये तेषात्मशृङ्गरतकाष्ठाम्बुवाहनवराष्टापतप्रभतनो कण्डीभवद्बहुलडिण्डीरजृम्बणसु चण्डीकृतोदरिमहा काण्डातिचित्रगतिशौण्डाद्यैमरदभाण्डप्रमेयचरिता चण्डाश्वकण्ठमदशुण्डालदुर्हृदयगण्डाविकण्डकर कृते त्ववतु नर्मात्मपृष्ठभृतभर्मात्ममन्दरगिरे